कः अस्ति सत्यसाई बाबाख्यः? प्रशान्ते पुट्टपर्तिग्रामे 26,900-तमे वर्षे प्राप्तजन्मा एषः विश्वजनैः भगवतः अवतारत्वेन आराध्यमानोऽस्ति। तत् किम् इति लोकाः तं महापुरुषं भगवन्तं मन्यन्ते। 96 देशविदेशेषु सर्वत्र प्रतिध्वनत् सत्यसाई इति दिव्यनाम्नः श्रवणमात्रेणैव भक्ताः आनन्दसागरे निमग्नाः भवन्ति। निर्व्याजं विश्वासम् अहैतुकीं भक्तिं च आदधति विशेषे अस्मिन्नेव परावरे परमपुरुषे सकला जनता। प्रतिमन्दिरं वा प्रतिवसति वा प्रतिपुरं वा प्रतिग्रामं वा प्रतिदेशं वा प्रतिगृहं वा निनाद्यते अस्य मङ्गलनाम। किं तावत् पृथिव्याम् अस्यां प्रतिबालं सायिनाम्ना अभिदधति पितरः। तत्किमिति प्रख्यातविज्ञानिनः विशेषशास्त्रज्ञाः चापि अस्य सान्निध्यं नितरां काङ्क्षन्ते। भौतिकशास्त्रधुरन्धरः सूरिभगवन्तमाख्यः वा वेङ्कटरमणाख्यः वा विश्वप्रसिद्धभिषग्वरः भट्टः वा सङ्गीतशास्त्रविशारदा सुब्बलक्ष्मीवर्या वा जनहृदयेषु प्रख्यातिं गतः घण्टशालाख्यः वा वाद्यप्रवीणाः अल्लारखा झाकिरुसेनादयः वा पण्डितोत्तमः गोकाक्वर्यः वा चलच्चित्रप्रपञ्चे चित्तापहाराः मनोजरजनीकान्तादयः वा सामान्यजनमानसरञ्जिकाः ऐश्वर्यपल्लव्यादयः वा न्यायशास्त्रविदग्धः नानी पाल्कीवाला वा रणधीरः फील्ड् मार्शलाख्यः वा वीरशूरः सैम् मानेक्षाः वा भारतस्य शिरोभूताः प्रधानमन्त्रिणः नरसिंहराव वाजपेयी नरेन्द्रमोदीवर्याः वा राष्ट्रपतिः शङ्कर् दयाल् शर्मा वा जनप्रियः अब्दुल् कलामः वा महान्तः व्यवसायिनः रतन् टाटा सुनील् मिट्टल् वेणुश्रीनिवासनादयः वा अगणिताः असङ्ख्याकाः ईदृशाः लोकविश्रुताः जगद्धस्ताः अपि आगताः उपविशन्ति च चिराय प्रतीक्षमाणाः तत् केवलम् अस्य मुखकमलदर्शनार्थम्। को वा हेतुरत्र आकर्षणे? तत् कथमिति अस्य दिव्यपुरुषस्य केवलेन ईक्षणेन जीवनस्य कृतकृत्यता अधिगता इति मन्यन्ते स्म एते मानवश्रेष्ठाः। मृत्युरपि अस्य स्वाधीने तिष्ठति। महाभक्ताः करणं सुब्बम्मा, नारायणन्, राधाकृष्णा शेट्टी, वाल्टर् कोवेन् चेति यद्यपि मृताः इति वैद्यैः घोषिताः अभवन् तथापि एते निश्चेतनाः जडकायाः स्वामिना तेषां नाम कथनमात्रेण सचेतनाः भूत्वा हस्ताञ्जलयः सन्तः सकृत् मरणशय्यातः उत्थापिताः अभवन्। भगवती सत्यसायिनी श्रीरामचन्द्रस्य दर्शनसौभाग्यं प्राप्तवान् वेङ्कटगिरिमहाराजः जानुभ्याम् उपविश्य नतोत्तमाङ्गः सन् स्वामिना वाहनेन गम्यमाने मार्गे दिव्यरजोकणान् स्वीकृत्य स्वाभिषेचनं कर्तुं सदा तपति स्म। तत् कथमिति यत् सः रामः यः मम आराध्यः पुनः सञ्चलति साईरामस्वरूपेण पुट्टपर्तितीर्थे इति कथयन्ती परमपूज्यस्य त्यागराजस्य इयं भक्ता नागरत्नम्मा देवायतनं निर्मीय आराधयति स्वेष्टदेवतां साईरामं त्यागराजस्य आराधनत्वेन। प्रासादे विद्यमानं वस्तुविषयं प्रकाश्य यत् शिरडीसाईनाथः चिञ्चोलीप्रदेशस्य महाराज्ञी च इत्येताभ्याम् एव ज्ञातम् आसीत् तत् साईनाथः तत्त्वं प्रथममेलनावसरे ज्ञापितवान्। ततः सा महाराज्ञी सविश्वासं शिरडीसाईनाथस्य रथम् आनीय सत्यसाईस्वामिने समर्पितवती। तत् कथमिति इयं लीला समपद्यत? सः शिरडीनाथः एव अधुना सत्यसाईनाथः इति प्रपञ्चं ज्ञापयितुं किम्? तत् कथमिति यत् कदाचित् पवित्रतमस्य तिरुपतितीर्थक्षेत्रस्य नैके अर्चकाः सर्वे प्रशान्तिनिलयं प्रति आगतवन्तः। भगवतः तिरुपतिवेङ्कटेश्वरस्य देवतायतने गर्भगृहे वेङ्कटरमणस्य दिव्यमूर्तिस्थाने भगवन्तं सत्यसायिनं दृष्ट्वा तत्रत्यः प्रधानार्चकः आश्चर्यचकितः सन् सपदि पुट्टपर्तिग्रामं गतवान्। भगवतः रमणमहर्षेः चिरं भक्तः स्वामी अमृतानन्दः पुलकिताङ्गः जातः यदा सः साक्षात् विघ्नेश्वरस्य दर्शनपरमभाग्यं प्राप्तवान्। कदाचित् बाल्ये कृतस्य साधनस्य फलं यत् प्राप्तव्यम् आसीत् किन्तु गच्छति काले विस्मृतं तच्च सत्यसाईनाथः निरूपितवान् तस्मै अमृतानन्दाय। अहो भगवतः शिवसुतस्य विनायकस्य साक्षात्कारेण को वा आनन्दातिशयः। साई विग्रहवान् प्रेम तत् कथमिति यत् स्वामी रामकृष्णपरमहंसस्य परम्परायां पूजितेन स्वामी अभेदानन्देन एवम् उक्तं सत्यसाईबाबावर्यस्य प्रणामावसरे।
तत् कथमिति यत् कैन्सर् इस् कैन्सल्ड् इति स्वामिनः कथनमात्रेण एव निरामयाः भवन्ति स्म आगताः आर्ताः विना औषधानि स्वास्थ्यानुग्रहः। स्पर्शात् दर्शनमात्रादपि वा अपरिहार्याः अपि रोगाः अपसारिताः क्षणात्। तत् कथमिति यत् कृष्णावतारः इति ग्रन्थस्य प्रसिद्धः रचयिता KM मुन्शीवर्यः स्वामिनः स्पर्शादेव पार्किन्सन्स् इति भयङ्कररोगात् मुक्तः अभवत्। भगवान् एव भक्तरक्षकः किल। तत् कथमिति यत् सर्ववेदवेद्यः अस्ति भगवान् श्री सत्यसाईबाबा इति उद्घोषयन्तः वेदशास्त्रपारङ्गताः गण्डिकोटसुब्रह्मण्यशास्त्रिणः कामावधानिनः उप्पुलूरिभैरागिशास्त्रिणः अपि स्वामिनः श्रीचरणयोः निपत्य दण्डवत् प्रणमन्ति स्म। तत् कथमिति यत् एकदा स्वामिनं नितरां भर्त्सयन् सर्वथा दोषारोपणं कुर्वाणः RK करञ्जियाख्यः ब्लिट्स् इति पत्रिकायाः प्रधानसम्पादकः अन्यदा स्वामिना साकं किञ्चिदिव कालं सम्भाष्य स्वमतं परिष्कृत्य स्वपत्रिकासु स्थूलाक्षरैः घोषणां कृतवान् यत् परब्रह्म भारते वसति इति। अत कदाचित् यदा स्वामी रामेश्वरे समुद्रस्य तीरे आसीत् तदा प्राग्वृत्तान्तान् स्मारं कार्तज्ञं विनिवेदयितुम् अष्टोत्तरशतमुक्तावलीयुतं हारं सः समुद्रः स्वस्वामिनः पादयोः समर्पितवान्। तत् किमिति स्मृतं सागरेण तदा। तत् कथमिति यत् भारतोद्धारकाः महापुरुषाः स्वामी शिवानन्दाः स्वामी चिन्मयानन्दाः अपि सत्यसाईनाथं सर्वसाधनसाध्यं सर्वलोकगम्यं मन्यमानाः प्रणिपातं कृतवन्तः। न तु परस्परं सन्न्यासिभावम् आश्रित्य प्रणामविधिः विहिता। तत् कथमिति यत् सहस्रशः जनाः स्वामिनम् अनुसर्तुं कामयन्ते, स्वामिनः उपदेशान् आचरितुं वाञ्छन्ति, स्वामिनः तत्त्वानि विचारयितुं प्रवर्तन्ते, स्वजीवनस्य व्यवहारस्य आचारविचारयोः आहारविहारयोः दृष्टेः च शुद्धीकरणं सम्पादयन्तः सन्ति। मम जीवनम् ईश्वरस्य प्रसादः, मम प्रतिकर्म स्वामिनः आराधनम् इति मन्यन्ते। तत् कथमिति यत् लोकसेवायै निःशुल्कं विद्यादानं निःशुल्कं चिकित्साव्यवस्थां सश्रद्धं होमपूजादिकं च कुर्वन्ति बहुत्र अस्मिन् जगति। तत् कथमिति कदाचित् अतिरुद्रमहायज्ञे अनुष्ठिते सति स्वामिनः सान्निध्ये बहुत्र विश्वे पौनःपुन्येन अतिरुद्रयज्ञाः आयोजिताः अभवन्। श्रीरुद्रप्रश्ने उच्चारिते सति प्रशान्तिनिलये आलोकं मानवाः मन्त्रमिमं शिक्षन्ते। व्यष्टिभावतः समष्टिभावं ततः सृष्टिभावं तस्मात् परमेष्टिभावं प्रति मानवकुलस्य उद्धारम् एकात्मभावस्य प्रतिष्ठापनं च कृतवान्। दैवात्रुते केन वा शक्यते अस्मिन् विश्वे। गीताचार्यः भगवान् श्रीकृष्णः उवाच यदा यदा हि धर्मस्य ग्लानिर्भवति धर्मसंस्थापनार्थाय सम्भवामि युगे युगे। सर्वजनमनस्सु सेवापरता वेदवाक्येषु विश्वासः सद्गुणत्वं सत्प्रवर्तनत्वं च पुनः अंकुरितं वर्धितं च। यदि इदं प्रतिज्ञातं धर्मसंस्थापनं नास्ति तर्हि किम् अन्यत् स्यात्। प्रशान्तिनिलयात् प्रसृतः प्रेमतरङ्गः सर्वासु दिक्षु प्रवहन् जगति अस्मिन् जीवन्तं प्रतिजनं क्लेदयन् नवमानवकुलनिर्माणं कुर्वन्नस्ति। यदि अयमेव दिव्यमहिमा न स्यात् तर्हि किम् अन्यः स्यात्। प्रेममय निस्वार्थता सत्यं शिवं सुन्दरं सत्यसाई जीवनं साक्षात् दैवं मानुषरूपेण इदं सर्वदेवतातीतम् अवतारचरित्रम् इति असन्दिग्धं भावयन्तु।